तृतीयः परिच्छेदः। अथ कोऽयं रसः इत्युच्यते। विभावेनानुभावेन व्यक्तसञ्चारिणा तथा रसतामेतिरत्यादिः स्थायिभावस्य चेतसाम्। तत् गतवर्षे भवताम् एषा कारिका आसीत् खलु? नासीत्। विभावेनानुभावेन व्यक्तसञ्चारिणा तथा रसतामेतिरत्यादिः स्थायिभावस्य चेतसाम्। इदानीम् अलङ्कारशास्त्रस्य प्रमेयेषु अत्यन्तम् उन्नतः प्रमेयः भवति रसः। प्रमेयः नाम ज्ञेयपदार्थः। प्रमा नाम यथार्थज्ञानं, प्रमाणं प्रमायाः उपकरणम् इति न्यायशास्त्रद्वारा भवद्भिः दृष्टं स्यात्। प्रमेयः अत्र रसः। अलङ्कारशास्त्रस्य प्रधानप्रमेय एव रसः। कवीनां काव्यमपि रसाय एव प्रवर्तते। काव्यस्य तत्त्वप्रतिपादकम् अलङ्कारशास्त्रमपि रसप्रधानतया एव भवितुमर्हति। यतोहि काव्यस्य उत्पत्तिः एव रसानुभवतः। कवेः अन्तरङ्गे रसानुभवः भवति। तमनुभवं सः वाचा यदा प्रकाशयति तदा तद् वाक् काव्यरूपेण अस्माभिः स्वीक्रियते। कवेरानन्दानुभवः काव्यकरणात् पूर्वमेव स्वहृदये सिद्ध्यति। आनन्दरूप शर्करापाकः तत्र उत्पद्यते। सः पाकः यः अस्ति तस्मिन् पाके यदा अस्माकं चित्तवृत्तिः एकवारं मज्जनं कृत्वा उपरि आगच्छति वाग्रूपेण तदा सा वाक् काव्यवाक् भवति। आनन्दानुभवं विना क्रियमाणं पद्यं तत् पद्यवत् दृश्यते, न तु पद्यं। काव्यवत् न भवति। शुष्कं काव्यं स्पष्टतया अनुभूयते। रसानुगुणशब्दार्थचिन्तास्तिमितचेतसः क्षणं स्वरूपस्पर्शोत्था प्रज्ञैव प्रतिभा कवेः इति मैमभट्टः उक्तः। क्षणं स्वरूपस्पर्शोत्था प्रज्ञैव प्रतिभा कवेः। रसानुगुणशब्दार्थचिन्तास्तिमितचेतसः क्षणं स्वरूपस्पर्शोत्था प्रज्ञैव प्रतिभा कवेः। काव्यस्य कारणं प्रतिभा इति भवद्भिः पूर्वं ज्ञातम्। अस्मिन् ग्रन्थे काव्यस्य कारणं तु न उक्तम्। काव्यकारणं विस्तरेण परिशीलितवान् जगन्नाथपण्डितः। किञ्चित् परिशीलितवान् काव्यप्रकाशकारः। हेमचन्द्रः अपि किञ्चित् उक्तवान्। काव्यस्य कारणं प्रतिभा। प्रतिभा प्रज्ञारूपिणी एव भवति। नवनवोन्मेषशालिनी प्रज्ञा प्रतिभा इति भवद्भिः
पूर्वस्मिन् सत्रे दृष्टमासीत्। प्रतिभां विना काव्यं न भवति। प्रतिभा यदा आविर्भवति सा प्रतिभा द्विधा इति राजशेखरः उक्तवान्। कारयित्री, भावयित्री। भावयित्री प्रतिभा कवौ भवति। भावयति नाम निष्पादयति इत्यर्थः। न, भावयित्री प्रतिभा सहृदये तिष्ठति, कारयित्री प्रतिभा कवौ तिष्ठति। अर्थात काव्यसृष्ट्यनुकूला प्रतिभा कारयित्री प्रतिभा, काव्यास्वादानुकूला प्रतिभा भावयित्री प्रतिभा। कविः एवं भवति, तस्य स्वभाव एव तथा भवति। यदा अंतरानन्दः अनुभूयते स्वयं यत्किंचित् कल्पनं प्राप्नोति सः, मनसि यत्किंचित् अर्थस्य परिकल्पनं प्राप्नोति, तत् परिकल्पने एव यदा मनः स्तिमितं भवति तदा एकस्मिन् क्षणे एव त्रिपुटीलयः भवति। त्रिपुटीलयः नाम कर्ता, करणं, कार्यं, ज्ञाता, ज्ञानं, ज्ञेयम् इति। येषां क्षणं क्षयः भवति। तदा किं भवति? साधारणीकरणम् इति भवद्भिः पूर्वस्मिन् वर्षे दृष्टमासीत्। तत् अत्रापि अग्रे अस्ति। साधारणीकरणम् उत्पद्यते, जनरलैजेशन्। तदा तत्र परिच्छेदः न भवति, लिमिटेशन् न भवति। तदा वस्तुतः स्वरूपस्पर्शः एव भवति। स्वरूपस्पर्शोत्था प्रज्ञा प्रतिभा। यथा तस्य चित्ते यादृश अर्थचित्रणम् उत्पन्नमस्ति, तच्चित्रे एव यदा चित्तं स्तिमितं जातं कवेः, तदा तत्र जगन्नाथभाषया भवति आवरणभङ्गः। आवरणभङ्गे जाते सति तत् चित्रं यदस्ति, तत् चित्रम् अस्मत् आत्मानन्देन मिश्रीभूतं सत् अस्माभिः स्वीक्रियते। तदा कविः चिन्तयति, ओ सम्यगस्ति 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 चिन्तयति। कल्पनमागच्छति चित्ते। आनन्दानुभवः यथा यथा गाढः अस्ति तथा तथा तत्र तीव्रता भवति। आनन्दस्य प्रकाशने तीव्रता भवति। तदा झटिति तद्भावना प्रकाशनानुकूल शब्दविन्यासः उत्पद्यते। तदेव प्रतिभायाः फलम्। तदा काव्यम् उत्पद्यते। तर्हि काव्यस्य उत्पत्तौ मूलं प्रेरणं रसानुभवः। रसानुभवं विना काव्यप्रवृत्तिर्न भवति। न हि रसादृते कश्चिदर्थः प्रवर्तते इति नाट्यशास्त्रस्य वाक्यम्। आनन्दं विना न भवति। तदेव किञ्चित् मूड् भवति। तादृश मूड् यदा भवति तदा क्रियते चेत् सम्यक् भवति। एवं सर्वासु कलासु अपि तद् मूड् अस्ति। सर्वेषु लौकिककार्येषु अपि तादृशं किञ्चित् मूड् अस्ति। तद् मूड् यदा उत्पद्यते तदा तत् शीघ्रं भवति। जनाः लोके कदाचित् स्वयमेव गानं प्रारभन्ते। कोऽपि न कथयति, गच्छन् तिष्ठति, हा इति गानम् आरभते। मूड् आगच्छति।
पुनः यदा स्वयं मूडागच्छति तदा यत् गानं क्रियते अस्माभिः तद् बहु सम्यक् भवति। अर्थात् अस्माकं मनः तत्र स्वयमेव प्रवेशं प्राप्नोति, सम्यक् अन्तर्मुखतां स्वयं प्राप्नोति। कवेः अपि स्थितिः तथैव भवति। गानस्य मूलम् आनन्द एव। आनन्दस्य अभिव्यक्तिरूपेण एव नाट्यं गीतं सर्वमप्यस्ति। सामान्यतः लोके पश्यन्तु, कश्चन बालकः आनन्दः यदा भवति तदा एवं डान्स् करोति। तत् शास्त्रीयं भवतु यत्किञ्चित् भवतु, आनन्दानुभवस्य अभिव्यक्तीकरणं तत्। एवम् अन्यः अपि केनचित् कारणेन उत्साहं प्राप्तवान्, केनचित् कारणेन अन्तः कापि शक्तिः उत्पन्ना चेत् गानं करोति। विरामः अस्ति, श्वः विरामः अस्ति इति न ज्ञातं पूर्वं, सायङ्काले ज्ञातं, तदा एवं सौण्ड् करोति। आनन्दाभिव्यक्तेः एवं संसारे सहजतया दृश्यते। कविः अपि तादृशः। चित्रकाराः अपि तादृशाः, शिल्पिनः। सर्वेषाम् आनन्दाभिव्यञ्जन उपायः भिन्नः। चित्रकारस्य रेखाविन्यासः, वर्णश्च, गानकर्तुः कण्ठध्वनिः, नाट्यकर्तुः भवति अभिनयः, कवेः भवति वाक्, शब्दार्थमयी वाक्। एवं माध्यमं भिन्नं भवति, किन्तु सर्वे एकमेव अन्तरनुभवं प्राप्तवन्तः। अन्तरनुभवस्तु सर्वेषां समानः भवति, नैव संशयः। किन्तु आसु कलासु कलाः इत्युच्यन्ते, आर्ट् कला, कलासु काव्यकलायाः महान् पुरस्कारः। किं कारणं? प्रायः सर्वासु कलासु केवलम् आनन्दः भवति। आनन्दानुभवेन कला उत्पन्ना, तादृशकला चित्रस्य कला रचनायाः कलाविन्यासस्य दर्शनेन जनानामप्यानन्दः भवति। गानश्रवणेन आनन्दः, चित्रवीक्षणेन आनन्दः, नाट्यवीक्षणेन आनन्दः। किन्तु नाट्यं दृष्ट्वा कश्चन व्युत्पत्तिं प्राप्नोति वा? नैव प्राप्नोति। डान्स् पश्यति चेत् व्युत्पत्तिं न प्राप्नोति। यदि गानं शृणोति व्युत्पत्तिं न प्राप्नोति। अस्ति वा गानतः व्युत्पत्तिः? कबीरस्य तत् गीयते चेत् व्युत्पत्तिः भवति। कबीरस्य यत् काव्यमस्ति तत् काव्यार्थद्वारा एव व्युत्पत्तिः, न गानद्वारा। काव्यार्थनिमित्ता व्युत्पत्तिः, गाननिमित्ता व्युत्पत्तिः न। कण्ठेन एवं नादस्वारस्यं प्रदर्शितवान् इति व्युत्पत्तिः न भवति। पुरुषार्थव्युत्पत्तिर्नास्ति। आनन्देन साकं पुरुषार्थव्युत्पत्तिः अथवा नालेज्, ज्ञानं
तत् काव्यस्य महत् कार्यं भवति। तो हि मानवानां जीवन उपकरणेषु अत्यन्तं श्रेष्ठं भवति वाग्रूपम् उपकरणं। वाक् अस्य सामर्थ्यम् अस्माभिः न ज्ञायते। वाङ्माध्यमेन प्रवर्तमानम् एतत् काव्यम् अत्यन्तं शक्तिमत् भवति। मधुसूदनसरस्वती हलायुधभट्टस्य मृतसञ्जीविनी व्याख्यायाः टिप्पण्यां लिखति, छन्दोभङ्गः क्रियते चेत् रसभङ्गः सम्भवति, अपि च रसभङ्गः यदा भवति तदा तत्र व्युत्पादकं यत् काव्ये ज्ञानमस्ति, काव्यज्ञानं, तत् ज्ञानमपि सुग्राह्यं न भवति। काव्यं तु अत्यन्तं व्युत्पादकमप्यस्ति इति लिखति। काव्यं व्युत्पादकम् इत्यत्र न संशयः। कयाचिदपि कलया व्युत्पत्तिः महती न भवति। किञ्चित् भवेत् तत् अकिञ्चित्करम् इत्युच्यते। अकिञ्चित्करम् तथा तत् गणनीयं न भवति। तो काव्यमाध्यमेन या व्युत्पत्तिः सा गणनीया व्युत्पत्तिः। काव्यस्य तत् सामर्थ्यं। पुनः सर्वासु कलासु तस्य स्वारस्यम् अस्माभिः ज्ञेयम्। अन्तः सारांशः कः? उदाहरणं सङ्गीतं स्वीकुर्वन्तु। सङ्गीतस्य सारभागः नादविन्यासविशेष एव। तत्र अस्माभिः इदानीं स्वीक्रियमाणं यत् गीतं भवति, गीतं शब्दार्थमयं तन्न प्रधानं। नादविन्यास एव प्रधानम्। नादविन्यासः प्रधानो भवति। नादविन्यासः स्वयं सुन्दरः। नादविन्यासः स्वयं सुन्दरः। तं सुन्दरं नादविन्यासं वयं शीघ्रं ग्रहीतुं न शक्नुमः। तस्मात् अस्माभिः तत्र चिह्नानि कल्पितानि सन्ति। ते सप्तस्वराः इति स्वीक्रियन्ते। केवलं एवमुच्यते चेत् न ज्ञायते। स रे ग म एवं कृतम्। यदा किञ्चित् मूर्तरूपं भवति तदा बुद्धिः गृह्णाति। अमूर्तता एव अत्यन्तमस्ति चेत् ग्रहणं न भवति। किञ्चित् मूर्तरूपं तत्र आपादितं सप्तस्वर अक्षरकल्पनया। किन्तु सामान्यैः केवलं स्वराणां जालं प्रदर्श्यते चेत् श्रोतुं न शक्यते। पश्यन्तु, अहमेकम् उदाहरणं वदामि। हिंदी गानं यत्किञ्चित् स्वीकुर्वन्तु। तू चीज बड़ी है मस्त मस्त इति पूर्वकालिकं किञ्चित् गानमासीत्। तदिदानीम् औट्डेटेड् जातमस्ति। किन्तु भीमफलास् इति रागः यः अस्ति सः औट्डेटेड् न भवति। भीमफलास् रागः भवति। तद् गानं गतं।
नादविन्यासः सुन्दरः यः अस्ति तस्य शब्दार्थविन्यासरूप गीतेन साकं यदा संयोगः कार्यते अस्माभिः तदा तत् नादसौन्दर्येण अत्र जडशब्दार्थमयं गीतं सुन्दरम् इव भाति। तावदेव। तथैव अस्ति खलु स्वारस्यं तथैव। सौन्दर्यस्य आपादनम् अत्र भवति, रेडियेशन् भवति। रेडियेशन् इत्युच्यते खलु, रेडियेशन् ज्ञायते वा? रेडियेशन् अंगारकं रक्तम् अंगारकं स्वीकृत्य कृष्णम् अंगारकं स्वीकृत्य अत्र टच् क्रियते किं भवति? अग्निः अत्रापि लग्नो भवति। एवं नादविन्यासः यदा शब्दार्थविन्यासम् एवं टच् करोति तदा शब्दार्थविन्यासः सुन्दरः इति अनुभवः, न शब्दार्थविन्यासः सुन्दरः। पर्वतोपरि प्रातःकाले अथवा सायङ्काले पर्वतस्य शिखरभागे सूर्यस्य रक्तप्रकाशः यदा एवं तत्र स्पर्शं करोति तदा शिखरं सुन्दरम् इति अनुभवामः। स्तुतः रक्तिमा रक्तवर्णः तत्र सौन्दर्यापादकः। सः पर्वतमूलकः न, सूर्यमूलकः। किन्तु जनानां, सामान्यजनानां किं भवति? नादमाधुर्यग्रहणं यदस्ति तत् किञ्चित् अमूर्तं। नादमाधुर्यं यदा शब्दार्थमय गानेन साकम् अप्लै क्रियते तदा तत् मूर्तरूपं प्राप्नोति। मूर्तरूपं यदा सिद्ध्यति तदा सुग्रहणं भवति। किन्तु जगति विद्यमानाः सर्वे एव पदार्थाः यथा यथा मूर्तरूपं प्राप्नुवन्ति तथा तथा क्वालिटी क्षीणं क्षीणं भवति। क्वालिटी मध्ये क्षयः भवति, नो डौट्। मूर्तरूपं यथा यथा पदार्थस्य सम्पद्यते तथा तथा क्वालिटी नश्यति। तद् भवन्तः परिशीलयन्तु, अवश्यं ज्ञायते। यतोहि तथैव वास्तवम्। यथा यथा मूर्तातीतरूपं प्राप्नोति तथा तथा तत् शुद्धम्। एवं दर्शनशास्त्रदृष्ट्या मोक्षादिशास्त्रदृष्ट्या अपि अयमेव परमार्थः। यथा यथा मूर्तरूपं भवति तत्तत् नश्वरम्। यत् सूक्ष्मं सूक्ष्मतरं ज्ञेयम् इत्युच्यते। सूक्ष्मं सूक्ष्मं मूर्तातीतरूपं प्राप्नोति तथा उन्नतस्तरं प्राप्नोति। कलाप्रपञ्चः अपि तथैव अस्ति। तस्य नादविन्यासः यः अस्ति, नादविन्यासः प्रतिभानुगुण्येन यथा कथञ्चित् कर्तुं शक्यते। इत्थमेव कर्तव्यः इति नास्ति। तत्र कश्चन नियमः भवति, तथैव क्रियते। नियममाश्रित्य कथञ्चित् कर्तुं शक्नोति। कञ्चन रागं स्वीकृत्य कथञ्चित् सः चेञ्ज् कर्तुं शक्नोति, स्वराः व्यत्यासं कर्तुमर्हति, किन्तु सौन्दर्यं भवेत्। सौन्दर्यमेव तत्र औचित्यस्य मानदण्डः। सौन्दर्यं यथा निष्पद्यते तथा तथा सः स्वरव्यत्यासं कर्तुम् अर्हति, स्वरपरिवर्तनं। तत्र प्रतिभाकारणं भवति। फ्लैश भवेत्, फ्लैश प्रतिभाकार्यमेव तत्। प्रतिभया यदा नादविन्यासः अस्माभिः सृज्यते नूतनतया तस्य सम्यक् प्रदर्शनं जनानां पुरस्तात् कर्तुं यत्किञ्चित् अवलम्बनम् आवश्यकं, तदर्थं गीतं शब्दार्थमयं क्रियते।
वस्तुतः सङ्गीतकला नादमाहात्म्यादेव प्रवर्तते, न प्रवर्तते इति कोऽपि वक्तुं न पारयति। यत्किञ्चित् गानम् इव कश्चन करोति तत् वेणुमाध्यमेन, तत्र कः शब्दार्थः अनुभूयते? न अनुभूयते। अथवा सितार, वीणा इत्यादिषु कः शब्दार्थः अनुभूयते? नैव अनुभूयते। सङ्गीते आनन्दप्राप्तौ शब्दः अर्थः न कारणम्। आनन्दस्य स्थानं भिन्नं, नादस्य सुन्दररूपतया वेरियेशन्। नाद वेरियेशन् एव कारणम्। पश्यन्तु, वरवीणा मृदुपाणि वनरुहलोचन राणि उच्यते चेत् आनन्दः न अनुभूयते, सामान्य वाक् भवति। तस्यैव यदा नादस्य मिक्सिङ्ग् किञ्चित् टच् क्रियते अस्माभिः, नादः यदा मिक्स् क्रियते तदा वरवीणा मृदुपाणि वनरुहलोचन राणि, इदानीं किं जातं? मिक्स् जातम्। स एव शब्दार्थराशिः पूर्वं यदा श्रुतः तदा भिन्नतया श्रुतः, इदानीं मिक्सिङ्ग् यदा जातं, रेडियेशन् जातं नादस्य। इदानीं वागर्थविन्यासः सुन्दरः इति जनैः स्वीक्रियते, तथैव खलु स्वीक्रियते। वस्तुतः नादः, तत् नादमनुसृत्य एव यः तिष्ठति सः रागप्रधानो भवति, रागप्रधानः। तस्मात् तु चीज़ बड़ी है, मस्त मस्त गानं नष्टं भवतु तस्य चिन्ता नास्ति। किमर्थं? गानस्य प्राणप्रदः अयं रागः खलु, रागः सिद्धः अस्ति। रागः सिद्धः। तेरे ಏನು ರೂಪಸ್ತಿಯಲ್ಲ, ಸಾವನ ಬಾದೋ मेरेनेनाव प्राचीन हिंदी गानमस्ति खलु, शिवरञ्जनी रागः। रागः यदा गृह्यते तदा तत् रागरञ्जितं गीतं नश्यतु तिष्ठतु यत्किमपि वा खेदः न भवति। सामान्यानां किं भवति? गीतं प्रनष्टं चेत् ओ तत् सम्यक् आसीत्, इदानीं न भवति, न स्मर्यते इति। दर्शनशास्त्रेषु अपि तथैव, यथा यथा वयं देहप्रधानाः स्मः तथा तथा नाशस्य भीतिः अधिका। यथा यथा वयम् आत्मनिष्ठा स्यामः तदा देहः पततु किमपि वा अस्तु, अहमात्मा न प्रणश्यामि इति स्थितिर्भवति। कथं स्वारस्यमस्ति? एवं सर्वत्र काव्येपि रसः आत्मरूपेण ग्राह्यः। सः कविः हिन्दू वा, इस्लां वा, क्रिश्चियन् वा, शूद्रः, ब्राह्मणः, क्षत्रियः एवं तु न भवति। रसप्रधानतया व्यवहारः काव्ये। रसः आनन्दमयः, स एव प्राणप्रदः। तमाश्रित्य वयं चिन्तयामः। कश्चन वेदान्तपण्डितः, महान् पण्डितः वस्तुतः शास्त्रे,
सः उक्तवान् माघकाव्यं मम बहु इष्टं, रसिकः इत्थं न वदति, संस्कृतवाङ्मये माघकाव्यम् इष्टम्, अयम् उचितः रसिकः न भवति। माघकाव्यं तादृशं न भवति। काव्यमेव नास्ति। मम क्लास्मेट् एकः आसीत्, श्यामशङ्कर इति। सः महाकाव्यानि मया पठनीयानि इति उक्तवान्। कथं पठनं कर्तव्यम् इति पृष्टवान्। कुमारसम्भवं प्रथमं पठतु, रघुवंशं पठतु, ततः परं किरातार्जुनीयं, ततः परं माघकाव्यम्, अन्ते नैषधकाव्यं, परं रघुवंशं पठनीयमेव, अन्ते पुनः। कुमारसम्भवं पठितवान्, रघुवंशं पठितवान्, ततः परमस्ति किरातार्जुनीयं। किरातार्जुनीयं स्वीकृत्य सर्गद्वयाभ्यन्तरे एव बहु बोर् भवति भो इति कथां प्रारब्धवान्। कथञ्चित् अन्तं गतं। माघकाव्यं स्वीकृतवान्, एकं सर्गं न समापितवान्, नैषधं स्वीकृतवान्, एकं सर्गं पठितवान्, त्यक्तवान्। रघुवंशं पुनः पठितवान्। रघुवंशवत् अनुभवः न भवति, कुमारसम्भवत् अनुभवः न भवति। वेदान्तपण्डितः यः उक्तवान् सः माघकाव्यं नैव पठितवान्। सत्यं नैव पठितवान्। मया माघकाव्यस्य अन्तपर्यन्तं 20 सर्गान्तपर्यन्तं कण्ठपाठः कृतः अस्ति, सर्गान्तं यावत्। सः नैव पठितवान्। कैश्चिदुक्तं माघे मेघे गतं वयः इत्यादिषु वाक्यं श्रुतमासीत्। एषः चिन्तितवान्, अद्वैतपण्डितः खलु, काव्यं तावत् न ज्ञायते, माघकाव्यं बहु सम्यक् स्वीकृतवान्। तथैव कथयति उच्चैः, ज्येष्ठः सम्प्रति सर्वैः श्रूयते, माघकाव्यं सम्यक्। पूर्वाग्रहेण पक्षपातेन एवं अन्यान्यग्रहणेन यदा आस्वादबुद्धिः प्रदर्श्यते सा बुद्धिः नश्वरी भवति, रसप्रधाना दृष्टिः भवति। सर्वत्र कलासु तथैव। तत्तत् स्वारस्यं तत्तन्माध्यमे काव्ये शब्दार्थवैचित्र्यरूपं द्वारमाश्रित्य रसप्रवेशः, संगीते नादविन्यासवैचित्र्यरूपद्वारेण रसप्रवेशः, चित्रे रेखावर्णविन्यासरूपद्वारेण रसप्रवेशः। एवमस्ति स्थितिः। तस्मात् तत्र तत्र तन्मर्मभूतः अंशः अस्माभिः ग्राह्यः। रसः काव्ये परमार्थः भवति रसः। व्युत्पत्तिः प्रधाना इति केचित् उक्तवन्तः। व्युत्पत्तिम् अनुभूयापि अन्ते आनन्दमेव प्राप्नुमः। लोकव्यवहारेपि वयम् अवलोकयामः, भवन्तः यत्किञ्चित् पठन्ति, लौकिकस्तरमेव स्वीकुर्मः, यत्किञ्चित् भवन्तः पठन्ति, पठनकाले सम्यक् अर्थावगमनं जातं चेत् आनन्दः भवति। ज्ञानस्यापि अन्तिमं फलम् आनन्दः। यदि आनन्दः जगति नास्ति तर्हि किमपि न भवति। रसो वै सः रसं ह्येवायं लब्ध्वानन्दी भवति, कोह्येवान्यात् कः प्राण्यात्, तैत्तिरीयोपनिषदि। यदि आनन्दः नास्ति तर्हि कोऽपि अत्र प्राणनं कुर्वन् न तिष्ठति।
प्राणी न तिष्ठति। येन केनचित् माध्यमेन आनन्दः लभ्यमानः तिष्ठेत्। येन केनचित् माध्यमेन पक्षिणः इतस्ततः धावनेन आनन्दः अथवा धान्यभक्षणेन आनन्दः, एवं येन केनचित् माध्यमेन आनन्दः लभ्यमानः एव भवेत्। मुमुक्षुः अपि लोके आनन्दम् अपश्यन्नेव, लोके सर्वं दुःखं दुःखमिति पश्यन् जन्म दुःख जरा व्याधि जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनं ज्ञानमिति प्रोक्तमिति। दुःखं दृष्ट्वा अपि सः मोक्षं प्राप्तुमिच्छति। अत्र दुःखं दृष्ट्वा मोक्षं प्राप्तुमिच्छति इत्यत्र तात्पर्यं किमस्ति? तत्र शाश्वतानन्दः लभ्यते। आनन्दमनुष्ये एव खलु प्रवृत्तिः। लोकस्तरीयानन्दः विषयानन्दः, सगुणानन्दः विषयानन्दः इत्युच्यते। यतोहि आनन्दः यः कोऽप्यस्ति चेत् तत्र यः कश्चन विषयः आक्रान्तः तिष्ठति। आनन्दे विषयः आक्रान्तः तिष्ठति। गानं शृण्मश्चेत् तत्र शब्दः, अर्थः, सङ्गीत, स्वरादयः अंशाः आनन्दम् आक्रम्य स्थिताः, मिश्रिताः। अत एव शब्दार्थानां नाशे सति आनन्दोऽपि नष्टो भवति। यथा चाक्लेट् भवति, चाक्लेट् यदा खादामः आनन्दः भवति, किन्तु चाक्लेट् यदा नष्टम् आनन्दं न अनुभवामः, माधुर्यं न प्राप्नुमः। माधुर्यं तत्र तत् चाक्लेट् रूपवस्तु यदस्ति तत् वस्तूपाधिरूपेण दृश्यते। तस्मात् सर्वं लिमिट् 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 जगति विद्यमानम्। मुमुक्षुः किं चिन्तयति? शाश्वतानन्दं चिन्तयति। आनन्द एव। यदि आनन्दः नास्ति तर्हि मुमुक्षुः मोक्षमपि न इच्छति। मोक्षे सर्वज्ञानमस्ति इति तु मोक्षार्थं कोऽपि न प्रवर्तते। लोके दुःखमनुभूय तत्र शाश्वतानन्दः अस्ति इति दृष्ट्या एव मोक्षे प्रवर्तते। आनन्दः प्रधानः। आनन्दशब्दस्य अर्थ एव पूर्णता। पुनदी समृद्धौ पूर्णतायाम् आनन्दः। पूर्णतायां यदि न्यूनता क्षतिः उत्पद्यते तदा आनन्दः नानुभूयते। न्यूनता अस्ति इति कारणात् आशा, कामः उत्पद्यते। आनन्दार्थं तस्मात् अलङ्कारशास्त्रेपि रसः प्रधानः। रसः एव काव्यस्य सारभूतः। दर्पणकारस्य काव्यलक्षणमपि तथैव अस्ति। वाक्यं रसात्मकं काव्यं। रसात्मकम् इति शब्दं सः निरूपयन् किमुक्तवान्? रस एव आत्मा जीवनाधायकः यस्य इत्युक्तवान् खलु। जीवनाधायकः। निरंतर रसोद्गार पद्य संदर्भ निर्भराः गिरः कवीनां स्थास्यन्ति न कथा मात्रमाश्रिताः इति कुन्तकः उक्तवान्। रसोद्गार संदर्भ निर्भराः कवीनां गिरः स्थास्यन्ति, कथा मात्रमाश्रिताः गिरः न स्थास्यन्ति। निरंतर रसोद्गार गर्भ संदर्भ निर्भरा गिरः कवीनां स्थास्यन्ति न कथा मात्रमाश्रिताः।
रसः एव प्रधानः, आनन्दः। लौकिकानन्दः विषयेण आक्रान्तः भवति। विषयः लोकदृष्ट्या उत्तमः नीचः शुभम् अशुभम् इत्यादिरूपेण यत्किञ्चित् भवति, विषयस्तु भवति। विषयं विना लभ्यमानः आनन्दः शाश्वतः भवति, अनन्तः भवति। सः मोक्षे लभ्यते इति शास्त्रोपदेशः अस्ति। तत् मोक्षप्राप्तौ सम्यक् भूमिका उत्पद्यते काव्यानुभवे। काव्यानन्दानुभवे यः परिपक्वः तस्य मोक्षभावना सम्यक् सिद्ध्यति। याज्ञवल्क्यस्मृतौ कथयति वीणावादनतत्त्वज्ञः सः मोक्षं प्राप्नोति। यतोहि वेदान्तस्य यत् ब्रह्म अस्ति, ब्रह्मानुभव उपायः, सः 100% लौकिकदृष्टान्तरूपेण अस्माभिः द्रष्टुं शक्यते रसप्रकरणम्। एवम् वेदान्तस्य ब्रह्मरूपप्रमेयः, अलङ्कारशास्त्रस्य रसरूपप्रमेयः यथा 100% समानं तथा अन्यशास्त्रे नास्ति। अत्यन्तम् अस्वारस्यमस्ति, अन्यस्मिन् शास्त्रे तथा नास्ति। वैयाकरणास्तु शब्दब्रह्म इति कथयन्ति। तत् कल्पना मात्र। यत् शब्दब्रह्म इति शास्त्रे श्रूयते, शब्दब्रह्म वेदः, शब्दब्रह्म वेदः। शब्दब्रह्मणि निष्णातः परं ब्रह्माधिगच्छति इति वाक्यं महाभारतात् उद्धरन्ति। ये शब्दब्रह्मणि निष्णातः नाम वेदे निष्णातः इत्यर्थः। जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते। शब्दब्रह्म वेदः इत्यस्मिन् अर्थे प्रयुज्यते। वैयाकरणानामत्र खेदः भवति चेत् मया किमपि कर्तुं न शक्यते। पुनः लोके यादृशस्य शब्दः इति व्यवहारः क्रियते, यादृशस्य सः शब्दः न इति तैः एव उच्यते, वैयाकरणैरुच्यते। रक्षोहागमलब्धसन्देहः प्रयोजनमिति व्याकरणप्रयोजनम् उच्यते। इति बहु विरुद्धमस्ति परस्परं। किमर्थं तथा जातं? व्याकरणशास्त्रस्य फलं भिन्नम्। एतैः अभिमानात् अहङ्कारात् व्याकरणशास्त्रस्य उत्कर्षः प्रदर्शनीयः इति निश्चयः स्वीकृतः। अभिमानात् हे अस्माकं शास्त्रमपि सामान्यं न इति चिन्तयति। यदा नखः अपि अहं चक्षुः स्याम् इति इच्छति। नखः हठात् इच्छति, तदा किं करोति? अत्र किमपि वैट् किमपि भवति खलु, अयं प्रकाशः भवति, एवं वर्णनं। नखस्य किं फलं, चक्षुषः किं? कुतः व्याकरणशास्त्रं प्रवृत्तं? तैरेव उक्तं रक्षोहागमलग्धसन्देहः प्रयोजनं। मोक्षः न ब्रह्मप्रतिपादनं व्याकरणशास्त्रस्य कार्यं न भवति। लोके गर्दभः, अश्वः, शुनकः इत्यादि अस्माभिः यदि पोष्यन्ते तर्हि क्षीरार्थं न, क्षीरार्थं धेनुः। व्याकरणशास्त्रं वेदस्य अङ्गम्।
वेदस्य अन्तः। इदानीं दर्व्याः किं प्रयोजनम् इति प्रश्नः। दर्व्याः किं प्रयोजनम्? परम्परया सर्वस्य सर्वं प्रयोजनं वक्तुं शक्यते। साक्षात् किं प्रयोजनं? दर्व्या उपवेशनं प्रधानं प्रयोजनं दर्व्याः एव। पुनः पात्रादिषु पाककरणे किञ्चित् प्रयोजनं वक्तुं शक्यम्। दर्व्याः प्रयोजनं तृप्तिः, न तृप्तिः। किमर्थम् इति कथयति सः। दर्व्या अस्माभिः दाल् इत्यादिकम् उपवेश्यते, न परिवेश्यते, तद्वत् ततः परं सा खादति, ततः परं सन्तोषः भवति। आपणं गत्वा कश्चन दर्वीं क्रीणाति चेत् तृप्त्यर्थं दर्वी आवश्यकी इति कथयति वा? व्याकरणशास्त्रस्य भिन्नं प्रयोजनं, तदर्थं प्रवृत्तं तत् शास्त्रं, तत् परिधव्येव व्याख्येयं, तद् मोक्षार्थं न। अयं वैयाकरणानां प्रमादः। अष्टाध्यायान् कुत्रचित् दर्शनं दर्शयतु, दर्शनशास्त्रं प्रदर्शयतु, शब्दब्रह्म भवति अस्माकम्। अन्यदपि तैरुक्तं परापश्यन्ति मध्यमा वैखरी, चत्वारि वाक् परिमिता पदानि इत्यस्ति खलु। तानि विदुर्ब्राह्मणा ये मनीषिणः गुहा त्रीणि निहितानीङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति। अस्माभिः उच्यमाना वाक् भवति वैखरी, तुरीया वाक्। परापश्यन्ति मध्यमा वैखरी, तत् परावाक्, परवाग्रूपेण ब्रह्म तिष्ठति। तत् परावाक् व्यवहार्यमेव भवति, न भवति। परवाक् ब्रह्मणः एव पर्यायशब्दः। परवाक्, ओंकारः, परमात्मा, भगवान्, देवः, कर्ता, ईशः पर्यायशब्दाः। व्याकरणशास्त्रे व्यवहार्यः शब्दः न भवति। व्याकरणशास्त्रे प्रतिपाद्यः शब्दः न भवति। वेदान्तप्रतिपाद्यं ब्रह्म, तद् ब्रह्मपर्यायशब्दः परावाक्। एवं प्रायः नैयायिकाः, वैयाकरणाः ये अन्ये दर्शनार्थम् अस्माभिः दार्शनिक अंशापि प्रतिपादनीयः इति यत्र हठं कृतवन्तः तत्रैव प्रमत्ताः, प्रमादं कृतवन्तः। तत् तेषां कार्यं न भवति। यथा नखस्य श्रवणरूपं कार्यं दर्शनरूपं कार्यं वा न भवति। तस्यैव किञ्चित् स्वारस्यमस्ति, तदेव तत् अस्य कार्यं भवति। अस्ति मोक्षः। यदि मोक्षः प्रतिपाद्यते एवमेव उपहतः भवति युक्त्या। कथं मोक्षः भवति? पुनः तत्र वैयाकरणानां मोक्षविषयक अंशे योग अंश एव महान् अस्ति। योगशास्त्रीय अंशः। वैयाकरणानां किमपि नास्ति। यण् सन्धेः ध्यानेन इत्थं भवति, तत्पुरुषसमासस्य ध्यानेन इत्थं भवति इत्यस्ति वा? न भवति। उत्तरासकस्य पुरस्तात् कथयति, अस्माकं पुरस्तात् मा कथयति। उत्तरासकः इति ज्ञायते वा? उत्तरासकः तत्र क्षेत्रे पक्षिणां प्राणिनां निवारणार्थं किं क्रियते? एवं कश्चन मानवः निर्मीयते, एवं तिष्ठति। तस्य पुरस्तात् गत्वा अस्माकं शब्दब्रह्म इति कथयति।
अलङ्कारिकाणां तु रसः। रसः आनन्दरूपेण लैव् अस्मान्। तथा शङ्कराचार्योक्तं स्वानुभवः शास्त्रञ्च यथासम्भवं प्रमाणम्। अन्ततः स्वानुभवः एव प्रमाणम् इत्युच्यते। शङ्कराचार्य आक्षेपः अपि कृतः। मीमांसादिशास्त्रद्वारा प्रतिपादितं यज्ञादिरूपं कर्म यदस्ति तस्य कर्मणः फलं मरणानन्तरम् इत्युच्यते। तद् मरणानन्तरं लभ्यते वा पुनः कुत्रचित् विघ्नः सम्भवति वा इति वक्तुं न शक्यं। विघ्नात् कदाचित् न लभ्यते, कर्म कृतं न लभ्यते, तथापि सम्भवेत्। लभ्यते वा न वा इति तु संशयास्पदं। किन्तु अस्माकं ब्रह्म यदस्ति तत् आत्मज्ञाने प्राप्ते सति ब्रह्मानुभव एव, न विघ्नः इति लैव् अत्रैव अनुभूयते। इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः। एवम् अस्माकं रसः अपि लैव्, न काल्पनिकः। शब्दब्रह्म तत्र गत्वा पृच्छतु वैयाकरणगोष्ठ्यां। नैयायिकानां तत् मुखं दुर्गन्धयुक्तं भवति। पृथिवी इत्युच्यते, मृत्तिका शिला खण्डा कठरं भवति मुखे। दुर्गन्धयुक्तं भवति।